हरिओम दशकम 56 रुचिरकं पीतकुण्डलमण्डल सुचिरमीशननर्थितपण्णगे अमरताडितदुण्डुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथं पदपङ्करुहाचिरं व्यहरतः करतालमनोहरं त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि पणिपतावसीदति सन्नता तदबलास्तव माधवपादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपतैस्तवैर्नुनुरीश भवन्तमयन्त्रितं फणिवधोगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं फणिरिपूर्णकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् पणिपतिर्निरगादुरगैः समं पणिवदो जनदत्तमणिव्रज ज्वलितहारदुकूलविभूषितः तटगतैः परमदाश्रुमिमिश्रितैः समगता स्वजनैर्दिवसावधौ निशिपुनस्तमसाव्रजमन्दिरं व्रजितुमक्षम एव जनोत्करे स्वपिति तत्र भवच्छरणाश्रये दवकृशानुरुरुन्द समन्ततः प्रबुदितानथ पालय पालये उदयदार्तरवान् पशुपालकान् अवितुमाशु पपाथ महानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णतयेव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् नारायणाखिलगुरो भगवन्नमस्ते।